सप्तविभक्तयः। संस्कृतभाषायां सप्तविभक्तयः सन्ति। प्रथमा, द्वितीया, तृतीया, चतुर्थी, पंचमी, षष्ठी, सप्तमी च। प्रथमा विभक्तिः। अस्याः अर्थः ने अथवा सेल्फ। प्रथमा विभक्तेः उदाहरणानि। बालकः पुल्लिङ्गे, फलं नपुंसकलिङ्गे, वानरः पुल्लिङ्गे, बालिका स्त्रीलिङ्गे। बालकः पठति। बालकः इति प्रथमा विभक्तिः। वानरः खादति। वानरः इति प्रथमा विभक्तिः। फलं पतति। फलम् इति प्रथमा विभक्तिः। बालिका नृत्यति। बालिका इति प्रथमा विभक्तिः। द्वितीया विभक्तिः। अस्याः अर्थः को अथवा टु। द्वितीया विभक्तिः। बालकं पुल्लिङ्गे, मालां स्त्रीलिङ्गे, पुस्तकं नपुंसकलिङ्गे, वृक्षं पुल्लिङ्गे। पुरुषः बालकं वदति। बालकम् इति द्वितीया विभक्तिः। छात्रः पुस्तकं पठति। पुस्तकम् इति द्वितीया विभक्तिः। बालकः वृक्षम् आरोहति। वृक्षम् इति द्वितीया विभक्तिः। बालिका मालां पश्यति। मालाम् इति द्वितीया विभक्तिः। तृतीया विभक्तिः। अस्याः अर्थः से, के द्वारा, के साथ, के कारण अथवा बाय विथ। तृतीया विभक्तेः उदाहरणानि। हस्तेन पुल्लिङ्गे, तूलिकया स्त्रीलिङ्गे, यानेन नपुंसकलिङ्गे, कन्दुकेन नपुंसकलिङ्गे। बालकः कन्दुकेन क्रीडति। कन्दुकेन इति तृतीया विभक्तिः। छात्रः तूलिकया लिखति। तूलिकया इति तृतीया विभक्तिः। सः हस्तेन क्षिपति। हस्तेन इति तृतीया विभक्तिः। बालकः यानेन आगच्छति। यानेन इति तृतीया विभक्तिः। चतुर्थी विभक्तिः। अस्याः अर्थः को, के लिए अथवा फोर, टू। चतुर्थी विभक्तेः उदाहरणानि।
पुत्राय पुल्लिङ्गे वृद्धायै स्त्रीलिङ्गे पठनाय नपुंसकलिङ्गे क्रीडनाय नपुंसकलिङ्गे पिता पुत्राय पारितोषिकं यच्छति पुत्राय इति चतुर्थी विभक्तिः बालकः क्रीडनाय गच्छति क्रीडनाय इति चतुर्थी विभक्तिः छात्राः पठनाय विद्यालयं गच्छन्ति पठनाय इति चतुर्थी विभक्तिः युवकौ वृद्धायै अन्नं यच्छतः वृद्धायै इति चतुर्थी विभक्तिः पंचमी विभक्तिः अस्याः अर्थः से अथवा फ्रम् पंचमी विभक्तेः उदाहरणानि वृक्षात् पुल्लिङ्गे मालायाः स्त्रीलिङ्गे अश्वात् पुल्लिङ्गे पत्रात् नपुंसकलिङ्गे वृक्षात् फलं पतति वृक्षात् इति पंचमी विभक्तिः मालायाः पुष्पं पतति मालायाः इति पंचमी विभक्तिः पत्रात् जलबिन्दुः पतति पत्रात् इति पंचमी विभक्तिः नरः अश्वात् पतति अश्वात् इति पंचमी विभक्तिः षष्ठी विभक्तिः अस्याः अर्थः का के की में से अथवा ऑफ एमंग षष्ठी विभक्तेः उदाहरणानि रामायणस्य नपुंसकलिङ्गे सीतायाः स्त्रीलिङ्गे भारतस्य नपुंसकलिङ्गे कृष्णस्य पुल्लिङ्गे वाल्मीकिः रामायणस्य रचयिता अस्ति रामायणस्य इति षष्ठी विभक्तिः त्रिवर्णध्वजः भारतस्य राष्ट्रपताका अस्ति भारतस्य इति षष्ठी विभक्तिः सीतायाः पतिः श्रीरामः अस्ति सीतायाः इति षष्ठी विभक्तिः सुदामा श्रीकृष्णस्य मित्रम् अस्ति श्रीकृष्णस्य इति षष्ठी विभक्तिः सप्तमी विभक्तिः अस्याः अर्थः में पर में से अथवा इन ओन एमंग सप्तमी विभक्तेः उदाहरणानि वृक्षे पुल्लिङ्गे वाटिकायां स्त्रीलिङ्गे हस्ते पुल्लिङ्गे पुष्पे नपुंसकलिङ्गे नीडे अंडानि सन्ति नीडे इति सप्तमी विभक्तिः
वानरः वृक्षे उपविशति वृक्षे इति सप्तमी विभक्तिः वाटिकायां छात्राः क्रीडन्ति वाटिकायाम् इति सप्तमी विभक्तिः युवकस्य हस्ते पुस्तकम् अस्ति हस्ते इति सप्तमी विभक्तिः शब्दरूपादिक्रमेषु संबोधना प्रथमा इति या दृश्यते सा न तु स्वतंत्रा विभक्तिः। शब्द रूपादि क्रमों में जो संबोधना प्रथमा नाम से देखी जाती है वो वास्तव में एक स्वतंत्र विभक्ति नहीं है। अपि तु सा प्रथमा विभक्तेः अंशभूता एव। लेकिन यह प्रथमा विभक्ति का केवल एक भेद मात्र है, यह स्वतंत्र विभक्ति नहीं है। इसका प्रयोग तो संबोधित करने के लिए अथवा किसी को बुलाने के लिए ही किया जाता है, इसलिए इसका नाम रखा है संबोधना प्रथमा।